हरिः ओम् नमः सर्वेभ्यः। अद्य कृदन्तप्रकरणस्य स्वाध्यायचर्चापाठः पूर्वस्मात् वर्गात् अग्रे अद्य पञ्चचत्वारिंशत्तमात् स्वाध्यायात् अग्रे अध्ययनम् अनुवर्तिष्यते। प्रारम्भे वन्दनम्। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नव्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। पूर्वस्मिन् वर्गे चतुश्चत्वारिंशत्तमं पाठं यावत् उत्तराणि अस्माभिः अधीतानि। अद्य अग्रे सरामः। The next exercise is 45 and 46. Both of these exercises have been answered by Sumati ji. पूर्वस्मिन् वर्गे अपि चतुश्चत्वारिंशत्तमः पाठः अनया एव पाठितः। अस्य उत्तराणि उक्तानि। So I will be unmuting you. Namaste. You will have to self unmute yourself. Namaste. नमस्ते महोदय, श्रूयते? नमस्ते। सम्यक् श्रूयते। प्रारभामहे। इदानीं प्रारम्भे पञ्चचत्वारिंशत्तमः पाठः, तदनन्तरं च षट्चत्वारिंशत्तमः पाठः। द्वयोपि उत्तराणि वक्तुं शक्यन्ते। आम् महोदय। प्रारभामहे। हां, नमः सर्वेभ्यः। पञ्चचत्वारिंशत्तमं गृहकार्यमस्ति। तत्र प्रथमप्रश्ने ण्यत् प्रत्ययं नित्यं बाधित्वा क्यप्। अत्र उदाहरणं द्वयं वर्तते। वृतु वर्तने इत्यस्मात् धातोः वृत्यम्, अपि च वृद्धु वृद्धौ भाषायाम् इत्यस्मात् धातोः वृद्ध्यम् इति। अत्र आदौ वृद्ध वर्तने इत्यस्मात् धातोः, तदनन्तरं वृद्धौ इत्यस्मात् धातोः उभयोरपि हलन्तत्वात् ऋहलो ण्यत् इति ण्यत् प्राप्ते ऋदुपदाच्च क्लृपिचतेः इति ऋकार उपधात् धातोः क्यप् प्रत्ययः भावे कर्मणि च भवति। प्रक्रिया कथम् इत्युक्ते वृत् प्लस् क्यप् ऋदुपदाच्च क्लृपिचतेः इति क्यप् प्रत्ययः, हलन्त्यं लशक्वतद्धिते वृत् प्लस् य किङिति च इति गुणनिषेधः वृत्यम् इति। तद्वदेव वृद्धु वृद्ध्यम् इत्यपि। द्वितीयप्रश्नः क्यप् प्रत्ययं विकल्पेन बाधित्वा ण्यत्। अत्र उदाहरणं द्वयं वर्तते। मृज शुद्धौ इत्यस्मात् धातोः मृजेर्विभाषा इति सूत्रेण ऋदुपदात् प्राप्तविभाषा अत्र अस्ति। आदौ किं भवति? स्वरूपत्वात् एते सर्वे स्वरूप प्रत्ययाः हलन्तत्वात् ऋहलो ण्यत् इति ण्यत् प्राप्नोति मृज शुद्धौ इत्यस्मात् धातोः। तदनन्तरं ऋदुपदाच्च क्लृपिचतेः इति ण्यत् प्राप्नोति। अधुना मृजेर्विभाषा इति विकल्पेन क्यप् प्राप्नोति। अतः अत्र प्राप्त विभाषा। क्यप् प्रत्यय भवति चेत् परिमृज्य, ण्यत् प्रत्यय भवति चेत् परिमार्ज्य। क्यप् प्रत्यय इत्यत्र परि प्लस् मृज, तत्र आदौ मृज धातोः उपदेशे जनुनासिक इति इत्संज्ञा तस्य लोपः। मृज प्लस् क्यप् परि इति स्थापयामः। मृज प्लस् क्यप्
हलन्त्यं लशक्पतद्धिते पूर्ववत् मृज प्लस य किङ् इति च इति गुणनिषेधः मृज्यः उपसर्ग उपसर्ग न हा उपसर्ग योजयामश्चेत् परिमृज्यः परिमार्ज्यः इत्यत्र मृज प्लस न्यत् ऋदुपदाच्च कृपिचितेः इति न्यत् विभाषा मृजेर्विभाषा इति वा क्यप् वा इति उक्तत्वात् क्यपानन्तरं न्यत् एव भवति ऋतुपदाच्च कृपिचितेः इति न्यत् अत्रापि हलन्त्यं चुटु तस्य लोपः मृज प्लस य मृजेर्वृद्धिः उरण्रपरः इत्यनेन मार्ज प्लस य चजोः कुगिन्यतोः इति कुत्वे प्राप्ते कदाचित् आवश्यके द्योत्ये न्यावश्यके इति कुत्वनिषेधः भवति तदानीं परिमार्ज्यः इति रूपः यदा कुत्वं भवति चेत् परिमार्ग्य इति रूपम् सत्यमस्ति अत्र स्लाइड् मध्ये परिमार्ग्य इति लिखितमस्ति सामान्यरूपेण चजोः कुघिण्यतोः इति णत्वं भवेत् परन्तु आवश्यके द्योत्ये तत्र कुत्वस्य निषेधः भवति कुत्वं चजो कुघिण्यतोः इति विधीयते तस्य आवश्यके द्योत्ये निषेधः भवति अतः अत्र आवश्यकार्थः अस्ति इति वदामश्चेत् परिमार्ग्यः अपरिमार्ज्यः तत्र णत्वं तत्र कुत्वं न भवति अन्ये अर्थाः सन्ति चेत् परिमार्ग्यः इति भवति अत्र अन्यः एकः कश्चन दोषः इदानीमेव दृष्टः अत्र लिखितमस्ति किल प्राप्तविभाषा इयम् अत्र वाक्यं पश्यामः ऋदुपधत्वात् ऋदुपधाच्च क्लुपिश्रुतेः इति क्यप भवति अस्य सूत्रस्य विषये विभाषा कुत्रापि नास्ति अतः प्राप्तविभाषा कस्य सूत्रस्य विषये अस्ति मृजेर्विभाषा इति सूत्रस्य विषये अस्ति अतः ऋदुपधाच्च क्लुपिश्रुतेः इत्यत्र प्राप्तविभाषा इति न लेखनीयम् ज्ञातं वा अवगतं where is the vibhasha is on a sutra which will give vibhasha which is mrujer vibhasha the way it is written in the document over here I'll read it I don't know if the document is in front of you I'll read it it says rudupadhatvat rudupadhacha klupichutehe iti kyapa prapta vibhasha yam so you have to add another statement over there pakshe mruje vibhasha iti vikalpena kyapa prapta vibhasha yam so this is okay because vibhasha is given by mrujer vibhasha not by rudupadhacha klupichutehe avagatam I'll remove that there is no need to discuss all that right now it's just okay to say pakshe ruhalor iti kyapa I can just say mrujer vibhasha iti tatra vikalpah अस्तु पक्षे रुहल्लोण्यते इति न्यत् भवति अत्र परिमार्ग्यः तथा परिमार्ज्यः उभावपि समीचीनमेव अग्रे गच्छामः विभाषा कृवृषोः विभाषा कृवृषोः इत्यत्र कृ धातु पश्यामश्चेत् धातुद्वयम् अस्ति धातुत्रयं वस्तुतः कृ कारणे भवादिप्रकरणे कृहिंसायां कृणोति इति डुक्रे तनादि अत्र आदौ कृ धातोः अचो यत् इति अजन्तत्वात् यत् प्राप्ते ऋदन्तत्वात् ऋहलोण्यत् इति न्यत् प्राप्ते विभाषा कृवृषोः इति कृयो वृषेश्च विभाषा क्यप् भवति क्यप् भवति चेत् कृत्यं वृष्यं ण्यत् भवति चेत् कार्यं वर्ष्यम् कृत्य तु पूर्वमपि दृष्टवन्तः अस्माभिः कृ प्लस् क्यप् भवति चेत् ककारपकारयोः अनुबन्धलोपः लशक्वतद्धिते हलन्त्यं तस्य लोपः कृ प्लस् य किङ् इति च इति गुणनिषेधः ह्रस्वस्य पिति कृति तुक् इति तुकागमः तदनन्तरं कृत्य इति रूपं विभक्ति कार्यम् अनन्तरं न्यत् प्रत्यये सति ऋदुपदाच्च कृपिचितेः इति न्यत् प्रत्यये सति कृ प्लस् न्यत् अत्र चुटु हलन्त्यं तस्य लोपः कृ प्लस् य अधुना नित्वात् अचोङिति इति अन्तिम ऋकारस्य वृद्धि आकारः उरण्रपरः कार् प्लस् य कार्य
विभक्ति कार्यम् इत्यादिकं कार्यम् इति। तद्वत् वृषु, वृष इत्यत्र सेचन हिंसा संक्लेशनेषु इति भुवादिप्रकरणस्य धातु वर्षति इति। अत्र ऋहलोर्ण्यत् प्राप्ते ऋद्धुपदाचाक्लृप्रिचतेः इति क्यपि विभाषा कृवृषोः इति विभाषा क्यप् प्राप्ते तत्र विकल्पत्वात् पुनः ऋहलोर्ण्यत् इत्येव ण्यत् प्रत्ययः भवति। आदौ एतदेव भवति, तदनन्तरं ऋदुपदाचाक्लृप्रिचतेः इति क्यप् प्राप्ते तत्र विभाषा इति कारणात् विभाषा कृवृषोः इति विकल्पत्वात् पुनः ऋहलोर्ण्यत् इति ण्यत् एव। अत्रापि पूर्ववत् वृष् प्लस् ण्यत् अनुबन्धलोपः, नकारस्य चुटु तकारस्य हलन्तं तस्य लोपः इति उभौ तयोः लोपः। वृष् प्लस् य पुगन्तस्य लघुपदस्य च इति उपधा ऋकारस्य गुणे रपरत्वे वर्ष प्लस् य वर्ष्य इति। क्यप् भवति चेत् वृष्यः। विभाषा कृवृषोः इति पाक्षिक क्यप् कारणात् ऋद्धुपदाचाक्लृप्रिचतेः इति क्यप् वृष्य इति रूपम्। तृतीय प्रश्न। one second. So अत्र किञ्चित् चिन्तनस्य कश्चन चिन्तनस्य विषयः, just think about it. अत्र प्रश्नं पश्यामः, this is not something specific to you, I'm just addressing the whole class. So प्रश्नं पश्यामः, अत्र क्यप् प्रत्ययं विकल्पेन बाधित्वा ण्यत् प्रत्ययः भवति इति प्रश्नः। अतः मूलरूपेण प्रारम्भे तत्र क्यप् प्रत्ययः स्यात्, तदनन्तरं केनचित् कारणेन सः प्रत्ययः विकल्पेन भवेत्, अतः तस्य उपरि बाधकरूपेण ण्यत् प्रत्ययः भवेत् इति अत्र अर्थः अस्ति। इदानीम् अत्र क्रू धातोः उदाहरणं पश्यामश्चेत् किं दृश्यते, प्रारम्भे तत्र ण्यत् प्रत्ययः अस्ति, तत् पक्षे आगच्छति, अधः तत्र उपरि क्यप् प्रत्ययः भवति। लुक् एट् दिस्, रुहलोर्ण्यते इति ण्यति प्राप्ते विकल्पेन क्यप् प्रत्ययः भवति। So this is actually a kyapa blocking ण्यत, whereas what the question asks is ण्यत blocking kyapa. There is a minor difference between the two. क्यप् प्रत्ययं विकल्पेन बाधित्वा ण्यत् प्रत्ययः उत ण्यत् प्रत्ययं विकल्पेन बाधित्वा क्यप् प्रत्ययः, अत्र कश्चन सूक्ष्मः भेदः अस्ति। किञ्चित् चिन्तयामः, इदानीमेव अन्ते सर्वं समानमेव। In one part there will be a ण्यत pratyay, in other part there will be a kyapa pratyay. But if we look at how the sutras are applied, one can say that in the example of kru, there was an original ण्यत pratyaya because of ruhalor ण्यत, and then on the top of it you have a kru pratyaya, kyapa pratyaya coming optionally. Whereas what is happening in is रुदुपधा चाकृपि चुते इत्यनेन मूलरूपेण क्यप् प्रत्ययः आसीत्, तदुपरि तद् बाधित्वा तत्र लुहरण्यते इति ण्यत् प्रत्ययः भवेत्। अतः क्यप् प्रत्ययं बाधित्वा ण्यत् प्रत्ययः भवति इति वदामश्चेत् अत्र मृज धातोः उदाहरणं तथा च वृष धातोः उदाहरणम् इति उदाहरणद्वयं समीचीनं। True, there is a small edge case to argue whether it is actually ण्यत् blocking kyapa or kyapa blocking ण्यत. So we can leave that out. There is nothing wrong, but it might cause some additional debate. So it's better to leave that out and go to a simpler answer. Okay? Avagatam? Avagatam? Think about it. Think about just the thing, something to think. That's why basically just two examples were asked. All that I had in mind was one is mruja and one is vrusha. That's it. अग्रे गच्छामः। आम्, तृतीय प्रश्न अस्ति, एकनिमिषम्। क्यप् ण्यत् यत्रयः अपि प्रत्ययाः भवितुम् अर्हन्ति इति। धातु द्वयमेव मया दृष्टम्। एकं तु वद, अनन्तरं हन। वद धातोः द्वौ धातु एव स्तः, अतः एव प्रश्ने धातु द्वयमिति उक्तमस्ति। हा, द्वौ एव किं? मया तु अन्यत् सर्वं न, फिल्टरिङ्ग् इत्यादिकं न कृतमेव। न, त्रयः अपि प्रत्ययाः किल। सामान्यरूपेण कः नियमः, एते सर्वे स्वरूपप्रत्ययाः सन्ति किल, क्यप ण्यत यत, अतः एतेषु केवलम् एकः एव प्रत्ययः प्रायः भवेत् इति नियमः। परन्तु तत्र केषाञ्चन धातूनां विषये द्वौ प्रत्ययौ भवता, यथा विभाषा कुरु वृषोः इति दृष्टं, नो चेत् मृजेर्विभाषा इति दृष्टं, तत्र द्वौ प्रत्ययौ भवतः। अनेनैव प्रकारेण केषाञ्चन धातूनां विषये त्रयः प्रत्ययाः, सर्वे त्रयः अपि प्रत्ययाः भवितुम् अर्हन्ति,
एतादृशाः सम्पूर्णं धातुपाठे केवलं द्वौ एव धातु वद तथा हन. If you look at the entire sheet number 1 and scan all the sutras, you will see that 95% of the dhatus get only one. केचन धातवः सन्ति तत्र द्वौ प्रत्ययो भवतः, परन्तु केवलम् एते द्वौ धातु एव स्तः यत्र सर्वेपि त्रयः प्रत्ययः भवितुम् अर्हन्ति. यतोहि वीडियो मध्ये भवद्भिः उक्तं अनेके धातवः सन्ति, उदाहरणतया वद इति उक्तम्. अथैव मया चिन्तितं, मया द्वौ एव प्राप्तं. प्रायः तत्र तर्हि दोषः एव स्यात्. इनफैक्ट in multiple places at certain places स्पष्टरूपेण मया उक्तमस्ति द्वौ एव धातु, परन्तु पुनरेकवारं शृण्मः. नो चेत् कोऽपि अन्यः धातुः लभ्यते चेत् अवश्यं वदतु. हा, अस्तु. आदौ तर्हि वद धातोः यत् प्रत्यय भवति चेत् ब्रह्मवद्यं सत्यवद्यं, क्यत् प्रत्यय भवति चेत् ब्रह्मोद्यं, ण्यत् प्रत्यय भवति चेत् वाद्यं. वदसुपि क्यप्च इति यत् तत्र चकारात् यत् प्रत्ययः, तेनैव सूत्रेण वदसुपि क्यप्चेन क्यप् प्रत्यय भवति चेत् ब्रह्मोद्यं, ऋहलोण्यत् इति वाद्यम्. अत्र तु भावे कर्मणि क्यप् प्रत्यय उत यत् प्रत्यय भवति. क्यप् प्रत्यय भवति चेत् भावे भवति चेत् कृद्वृत्तौ तिङन्तस्य उपयोगः न भवति. कर्मणि भवति चेत् तिङन्तवृत्ति भवति. भावे क्यप् अथवा यद् भवति चेत् ब्रह्मणः वदनं ब्रह्मोद्यम् उत ब्रह्मवद्यं. कर्मणि भवति चेत् ब्रह्मणा उद्यते तत् ब्रह्मोद्यम् उत ब्रह्मवद्यम्. अत्र वदसुपि क्यप्च इत्यनेन वधेः धातोः सुबन्ते उपपदे अनुपसर्गे क्यप् प्रत्ययः चकारात् यत्. अनन्तरं हन धातु पश्यामश्चेत् अदादि परस्मैपदी अनिट् धातु एतत्. यत् क्यप् ण्यत्, यत् इत्यस्य रूपं वध्य, क्यप् इत्यस्य ब्रह्महत्य अश्वहत्य इत्यादि, ण्यत् इत्यस्य घात्यम् इति. यत् प्रत्यय कथमिति चेत् अच्छो यत् इत्यस्मात् इत्यत्र एकं वार्तिकम् अस्ति. हनो वा यत् वधश्च वक्तव्यः इति वार्तिकम्. तेन हन धातोः वध इति आदेशः अपि यत् प्रत्ययोऽपि. यत् तत्र तकारस्य लोपः वध्य इत्येव. क्यप् प्रत्यय तत्र ब्रह्महत्य उत अश्वहत्य. सूत्रमस्ति हनस्तच इति. हनस्तच इति सूत्रे अनुपसर्गे सुपि उपपदे भावे क्यप् प्रत्यय भवति. ब्रह्मन् प्लस हण प्लस क्यप् इति स्वीकुर्मश्चेत् ब्रह्म हण अनुबन्ध लोपानन्तरं ब्रह्म हण य, तदनन्तरं कृत्तद्धितसमासश्च अस्ति. प्रातिपदिक संज्ञा न लोप प्रातिपदिकान्तस्य च नकारस्य लोपः ब्रह्म हत्या. तत्र अत्रापि ह्रस्वस्य प्रतिकृति तुक् इति तुकागम इत्यादिकम्. ण्यत् प्रत्यय भवति चेत् हन प्लस ण्यत् ऋहलोण्यत् इति ण्यत्. ह्रस्वस्य प्रतिकृति तुक् नास्ति. कथम् आगच्छति तकारः तत्र? ब्रह्म हत्या इत्यत्र तकारः कथम् आगच्छति? कोऽपि अन्यः जानाति चेत् वदतु. There is no ह्रस्वस्य प्रतिकृति तुक् here. हनस्तच इत्येव इति मन्ये. हनस्तच इत्येव. तत्रैव तकार अस्ति किल. हनस्त ह्रस्वस्य प्रतिकृति तुक् कुत्र आगच्छति? You just भवत्या इदानीम् उक्तं. अस्तु अस्तु, भ्रान्त्या उक्तं. हनस्तच इत्येव तत्रैव तकार अस्ति. भ्रान्ति अस्ति चेत् चिन्ता मास्तु. अग्रे गच्छामः. अत्र कुत्रापि ह्रस्वस्य प्रतिकृति तुक् नास्ति. ब्रह्महत्या इत्यत्रापि हनस्तच इत्यत्र तकारः अनुपसर्गे अपि क्यप् प्रत्ययः तत्र तकारः आगच्छति. अग्रे अपि घात्यम् इत्यत्रापि ह्रस्वस्य प्रतिकृति तुक् नास्ति. आम्, सत्यम्. अग्रे गच्छामः. अधुना ण्यत् प्रत्यय प्रक्रिया कथमिति चेत् हन प्लस ण्यत् ऋहलोण्यत् इति ण्यत् प्रत्यय भवति. अनुबन्ध लोपः चुटु हलन्त्यं तस्य लोपः. हन प्लस य इति स्थिते हो हन्तेर्निन्येषु इति
हन्तेर् हकारस्य कवर्गादेशः भवति नीति प्रत्यये परे तेन हनि इत्यस्य घन प्लस य कुत्वे हकारस्य कुत्वे घकारः तदनन्तरं हनस्तोच्छिन्नलोहो अच्छिन्नलोहो इति सूत्रेण हनस्तकाराधीशो भवति नीति प्रत्यये परे छिन्नलो वर्जयित्वा तेन घ न य इति स्थिते घ त य इति भवति हनस्त छिन्नलोः इति सूत्रेण तदनन्तरम् अत उपधायाः इति उपधावृद्धि घा त य विसर्ग विभक्तिकार्यम् इत्यादिकं कृत्वा घात्यम् इति रूपम् तर्हि हन धातोः तदनन्तरं वद धातोः प्रत्ययत्रयमपि यत् क्यप् न्यत् उत्तमं सामान्य एते सर्वे त्रयः स्वरूपप्रत्ययाः अतः त्रयः अपि प्रत्ययाः तत्र न कुत्रचित् भवितुम् अर्हन्ति अत्र एतेषां सर्वेषां विषये अपि अत्र हनो वा यत् वधस्य वक्तव्ये इति विशिष्टरूपेण वार्तिकमुक्तमस्ति नो चेत् वदधातोः विषये विशिष्टरूपेण सर्वे एते शब्दाः प्रत्ययाः उक्ताः सन्ति तत्रापि वदधातोः विषये सुबन्ते उपपदे एव क्यप् तथा यत् अन्यत्र सर्वत्र ण्यत् अनेन प्रकारेण सर्वे प्रत्ययाः भवितुम् अर्हन्ति अग्रे गच्छामः चतुर्थ प्रश्न अस्ति यत् प्रत्यय बाधकं न्यत् प्रत्ययं बाधित्वा क्यत् प्रत्यय यत् प्रत्यय बाधकं न्यत् प्रत्ययं बाधित्वा क्यत् प्रत्ययः उदाहरणमस्ति तस्मात् पूर्वं यत् प्रत्ययं नित्यं बाधित्वा ण्यत् प्रत्ययः चतुर्थम् ओह आम् यत् प्रत्ययं नित्यं बाधित्वा न्यत् प्रत्ययः अत्र उदाहरणमस्ति आङ् पूर्वात् सुनोतेः तदनन्तरं यु वपि रपि लपि त्रपि चम् इत्येतेभ्यः ण्यत् प्रत्ययः भवति आदौ सूत्रमस्ति उदाहरणम् आदौ पश्यामः उदाहरणं स्तुत्य वृत्य आधृत्य इत्यादि अधुना ष्टुयि स्तुतौ इति धातोः अजदत्वात् अचो यत् इति यत् प्रत्यये प्राप्ते तद् अग्रिमप्रश्नस्य उत्तरमस्ति भगिनी वी आर् ऑन द फोर्थ क्वेश्चन यत् प्रत्ययं नित्यं बाधित्वा ण्यत् प्रत्ययः भवति तत्र आङ् पूर्वात् सुनोते इति उक्तं किल आम् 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 सत्यं सत्यम् अहं लैपटॉप मध्ये अनन्तरं लघु मोबाइल मध्ये मम नोट्स् त्रयमपि दृष्ट्वा वदामि अत्र अस्तु अस्तु तर्हि तत्र अधिकं स्पष्टीकरणं दातुम् इच्छति चेत् वदतु नो चेत् अग्रे गच्छामः चतुर्थं यत् अस्ति हा चतुर्थ प्रश्न अस्ति आङ् पूर्वकात् सुनोतेः यु वपि रपि लपि त्रपि चम् इत्येतेभ्यः ण्यत् प्रत्ययः भवति सूत्रं तु आसुयु वपि रपि लपि त्रपि चमश्च इति सूत्रः तत्र आङ् पूर्वात् सुनोतेः एतेभ्यः धातुभ्यः ण्यत् प्रत्ययः भवति क्षणमेकम् हा अजन्तत्वात् अत्र अचो यत् इति यत् प्रत्ययस्य अपवादः आसाव्यं याव्यं वाप्यं राप्यं लाप्यं त्राप्यं आचाम्यम् इत्यादिकम् अत्र सु शुयि अभिशवे इति स्वादि गणस्य धातु न तु भ्वादिगणस्य अदादिगणस्य धातु तद् न शुयि अभिशवे इति धातोः आदौ हलन्त्यम् इति
धातोः अनुबन्धलोपः धात्वादेशः सः इति सु आ इति उपसर्गपूर्वकात् सु धातोः ण्यत् प्रत्ययः आसूयु वपि रपि लपि त्रपि चमश्च इति अनेन सूत्रेण आङ् उपसर्गपूर्वात् आङ् उपसर्गस्य उपस्थितौ ण्यत् प्रत्ययः भवति आ प्लस् उ प्लस् य अत्र हलन्त्यं चतु इत्यादिकं कृत्वा तदनन्तरं आ प्लस् सौ प्लस् य अचोनिति इति अन्तिम उवर्णस्य वृद्ध्यादेशे औकारे आ सौ य धातोस्तन्निमित्तस्यैव इति औकारस्य आवादेशे आ प्लस् य आसाव्य इति तदनन्तरं याप्यं तत् प्रत्येकं स्वीकृत्य प्रक्रियायाः अत्र आवश्यकता नास्ति। अग्रिमं वप् इत्यस्य वदतु एकवारं, तर्हि अग्रे गच्छामः। वाप्यम् अस्ति किल, लिखितमस्ति वा तत्र? हाँ वाप्यम् इति प्रक्रियाम् उक्त्वा अग्रे गच्छामः। वप् वप् इत्यत्र किं भवति इत्युक्ते पकारः अन्ते अस्ति किल, पवर्गान्तात् धातोः आकारोपधात् धातोः यत् प्रत्ययः भवति पोर्दुपधात् इति सूत्रेण तत् तद् पोर्दुपधात् इति यत् प्रत्ययः बाधित्वा आसूयु वपि रपि लपि त्रपि चमश्च इति सूत्रेण ण्यत् प्रत्ययः भवति। वप् प्लस् ण्यत् अनुबन्धलोपः वप् प्लस् य ण्यत् इत्यस्य अतोपधायाः इति वृद्धि कृत्वा वाप् प्लस् य वाप्यं विभक्तिकार्यम् इत्यादिकं कृत्वा वाप्यम् इति अस्माकं रूपं भवति। समीचीनम्, अग्रे गच्छामः। फिफ्त् अस्ति यत् प्रत्ययबाधकं ण्यत् प्रत्ययं बाधित्वा क्यप् प्रत्ययः। यत् प्रत्ययबाधकं ण्यत् प्रत्ययं बाधित्वा क्यप्। उदाहरणं द्वयमस्ति, त्रयं प्रत्युत स्तुत्यः वृत्यः आदृत्यः। स्तुत्यः इत्यत्र ष्टुयि स्तुतौ इति अदादि गणस्य धातु उभयपदी स्तौति स्तुतः स्तुवन्ति स्तुते स्तुवाते एतत् अत्र आदौ ष्टुयि स्तुतौ इत्यस्मात् धातोः हलदन्त्वात् ऋहलोण्यत् इति ण्यत् प्राप्ते ओरावश्यके इति आवश्यके द्योत्ये उवर्णान्तात् धातोः ण्यत् प्राप्ते आसूयु वपि रपि लपि त्रपि चमश्च अस्यापि प्राप्ति नास्ति। अधुना एतिस्तुषास् वृद्रुजुषक्यप इति सूत्रेण सुपि अनुपसर्गे भाव इति तत्र सर्वं निवृत्तम्। अत्र एति इन् गतोः धातोः स्तुषास् व्रि वर्णे दृ आदरे इत्यस्मात् धातोः क्यत् प्रत्ययः भवति। तदनन्तरं वृत्य आधृत्य उभयत्रापि वृ इति धातोः दृ इति धातोः अजन्तत्वात् अचोयत् इति यत् प्रत्यय प्राप्ते ऋहलोण्यत् इति ण्यतं बाधित्वा एतिस्तुषास् वृद्रुजुष्क्यप् इति क्यबेव अत्र भवति। वृ प्लस् क्यप् अनुबन्धलोपे वृ प्लस् य किङिति च इति गुणनिषेधः। अत्र ह्रस्वस्य पिति कृति तुक् इति तुकागमे वृत्य इति रूपम्। अस्तु, अग्रे गच्छामः। सेकेंड क्वेश्चन,
We need to rush a little bit faster. Like rush a आम् little. आम् आम् अग्रे गच्छामः. सिद्धिं दर्शयतु. अत्र अमावास्या अमावास्या इत्यत्र वस् धातोः अमावास्या इत्यत्र क्षन्तव्या सिक्युरिटी आगतवती अमावास्यादन्यतरस्याम् इत्यत्र अमा शब्दः सहार्थे वर्तते तस्मिन् उपपदे नाम अमा उपपदे वसे धातोः काल्याधिकरणे ण्यत् प्रत्ययः भवति अन्यतरस्यां वृद्ध्यभावो अपि निपात्यते अत्र सिद्धान्तकौमुद्यां वृद्धौ सत्यां पाक्षिकह्रस्व निपात्यते इति काशिकौ तु वृद्ध्यभाव निपात्यते यत्किमपि रूपं तु एकमेव अमावास्या इति अमा प्लस् वस् प्लस् ण्यत् अमावास्याद अन्यतरस्याम् इति ण्यत् अनुबन्धलोपः अमा प्लस् वस् प्लस् य अत उपधायाः इति वकारोत्तर अकारस्य उपधाकारस्य वृद्धि प्राप्ते प्रकृतसूत्रेण अन्यतरस्यां वृद्ध्यभावो वा नो चेत् पाक्षिक ह्रस्वो वा एतदेव अमावास्या इति रूपम् द्वितीयमस्ति आनायः अत्र तु भवद्भिः बहु उक्तम् आनायः नाम दक्षिणाग्नि इत्यस्य एकः विशेषः आनायः इति निपात्यते अनित्ये अभिधेये आनायो अनित्ये इति सूत्रेण अत्र आङ् पूर्वकात् ण्यत् आय् आदेशः उभौ अपि निपात्यते आ प्लस् नी प्लस् ण्यत् अनुबन्धलोपः आ प्लस् नी प्लस् य अत्र आय् आदेशः अपि निपात्यते इति कारणात् आ प्लस् न प्लस् आय् प्लस् य मेलनेन विभक्तिकार्येण आनायः इति रूपम् तृतीयं प्रणायः इति अत्रापि नी प्राप्रणेति धातोः नूनः प्र प्लस् नी प्लस् ण्यत् प्रणायो असम्मतौ इति सूत्रेण अत्र सम्मति नाम अविद्यमाना सम्मति अस्मिन् इति असम्मति समननं सम्मतिः सम्मतता पूजा यस्य नास्ति इत्युक्ते प्रणायश्चोरः एकं तु चोरः इत्यपि अन्यत् उदाहरणम् अत्र दत्तं ज्येष्ठाय पुत्राय पिता ब्रह्म प्रब्रूयात् प्रणायो अन्तेवासिने नान्यस्मै कस्मैश्चन इत्यत्र चोर अत्र अर्थ तु न संगच्छते तेन निष्कामी इत्यपि अर्थः तर्हि अर्थद्वयम् अपि मिलित्वा यत्किमपि एकं स्वीकृत्य प्र प्लस् नी प्लस् ण्यत् अनुबन्धलोपे पूर्ववद् आयादेशे तदनन्तरम् उपसर्गात् समासेऽपि नोपदेशस्य इति उपसर्गनिमित्तात् प्र इति उपसर्गनिमित्तात् नोपदेशस्य धातोः नी इति नोपदेशस्य धातोः नकारस्य णत्वे ण प्र प्लस् न प्लस् आय् प्लस् य विभक्तिकार्यं प्रणायः इति तदनन्तरं वाक्यं वच् प्लस् ण्यत् वच् धातोः चकारस्य हलन्तत्वात् ऋहलोण्यत् इति ण्यत् प्रत्यये अनुबन्धलोपे वच् प्लस् य तदनन्तरम् अत उपधायाः इति नित् प्रत्यये परे अकारस्य वृद्धि आकारे वाच् प्लस् य चकारस्य कुत्वे चजोः कुगिन्यतोः इति कुत्वे ण्यति प्रत्यये परे वाक् प्लस् य विभक्तिकार्यं कृत्वा वाक्यम् इति पञ्चमम् आचाम्यम् इत्यत्र अस्माकं धातु अस्ति चम् इति चम् इत्यत्र मकारस्य हलन्तत्वात् ऋहलोण्यत् प्राप्ते पोर्दुपधात् इति
पवर्गान्तात् धातोः अकार उपधात्तात् अकार उपधात् यत् प्रत्यय भवति भावकर्मणे अर्थे ञतो अपवादः। अत्र अनुदित सवर्णस्य च प्रत्ययः इति मकारान्तस्य अपि पवर्गे मकारे पवर्गे अन्तर्भवति। आ प्लस चम प्लस ण्यत अनुबन्धलोपे आ प्लस चम प्लस य अतोपधायाः इति किञ्चित् उचित अहं PDF पश्यामि। हाँ, अतोपधायाः इति नित् प्रत्ययपरे उपधाकारस्य वृद्धि आकारः आचाम्यम् इति रूपम्। अग्रे सरामः महोदय। Just 1 second. Let me just quickly open up. I don't remember if I taught this particular aspect. Give me 1 minute. Let me just quickly skim through the PPT. It was in the next class. Okay. Astu, agre gachamah. We'll go to the next one. I had a couple of points, but I'll mention them at the right time. We'll go to the next one, 46th. अस्तु, अत्र अधोदत्तानां निपातनानां सिद्धिं प्रदर्शयत इति प्रथमम् उदाहरणमस्ति प्रयोज्य इति, प्रयोक्तुं शक्यः। अत्र युज् समादौ दिवादिगणस्य धातुः अस्ति। युज् उपदेशे जनुनासिकयते इति युज् इति रूपं। तदनन्तरं युज् प्लस ण्यत् ऋहलोड् ण्यत् इति हलन्तत्वात् ण्यत् प्रत्यये हलन्त्यं चुटु इति अनुबन्धलोपे तस्य लोपः युज् प्लस य प्र इति उपसर्गं सर्वं योजनीयं। तदनन्तरं युज् प्लस य इति स्थिते पुगन्तस्य लघुपधस्य च इति उपधा उकारस्य गुणादेशे ओकारे योज् प्लस य। अत्र चजोः कुङिञ्यतोः इति कुत्वे प्राप्ते ञ आवश्यके इति कुत्वनिषेधः। योज् प्लस य उपसर्ग संयोज्य प्रयोज्य इति रूपम्। ञ आवश्यके इति कुत्वनिषेधः नास्ति। प्रयोजनयोज्यौ शक्यार्थे इति शक्येद्योत्ये कुत्वनिषेधः अस्ति, आवश्यकं नास्ति। अत्र सूत्रमेव प्रयोजनयोज्यौ शक्यार्थे। The sutra itself gives you two ready-made words. It's right here on the next slide. Here, look at this. प्रयोजनयोज्यौ शक्यार्थे यत्र आवश्यकस्य कोऽपि विषयः नास्ति। तत्र नी प्लस युज इत्यत्र चजोको घिण्यतो इति ण्यत्वे प्राप्ते यत्र कुत्वनिषेधः स्वयमेव निपात्यते। आम् आम्। Let me write it down. You can go ahead. I'll write it down. हाँ, ओके। द्वितीय उदाहरणमस्ति अस्ति सानाय इति। सानाय इत्यत्र सम् इति उपसर्गात् पूर्वात् नी धातोः नी प्रापणे इति अस्मात् धातोः ण्यत्। सानायं नाम हविः। अत्र सूत्रमस्ति पाय सानाय निकाय धाय मान हविर्निवास सामि धेनीषु इति सूत्रेण ण्यत् प्रत्ययः निपात्यते। सम प्लस नी प्लस ण्यत् अचोनिति ण्यत् प्रत्ययस्य अनुबन्धलोपे कृत्वा अचोनिति इति अजन्तस्य अङ्गस्य नित् प्रत्यये परे वृद्धि साम प्लस नै प्लस य। तदनन्तरम् आयादेश अपि निपात्यते उपसर्गस्य दीर्घत्वं च। तेन साम प्लस नाय साम्नाय।
मोनुस्वारः इति मकारस्य अनुस्वारे, अनुस्वारस्य ययि परसवर्णः इति नकारे साण्णाय इति रूपम्। तृतीयं समूह्य इति सम इति उपसर्गात् पूर्वात् वह धातोः ण्यत् प्रत्ययः रुहलोण्यत् इति वह धातोः हलन्तत्वात् सम प्लस वह प्लस य अनुबन्धलोपानन्तरम् अधुना अग्नौ परिचायोपचाय समूह्याः इति सम्पूर्वकात् वहे सम्प्रसारणं दीर्घत्वं च निपात्यते अग्नाव अभिधेये। तेन वह धातोः सम्प्रसारणं वकारस्य सम्प्रसारणम् उकारे तस्य दीर्घत्वमपि निपात्यते। तेन उकारस्य ऊकारः सम प्लस ऊः प्लस य समूह्य। अग्नि नास्ति चेत् संवाह्यम् इति रूपं स्यात्। अनन्तरं धाया। धाया इत्यत्र धा प्लस ण्यत् पाय सान्नाय निकाय धाया मान हविर्निवास सामि धेनीषु इत्यनेन ण्यत् प्रत्ययः निपात्यते सामि धेनि अभिधेये। सामि धेनि शब्दः ऋग्विशेषस्य वाचकः। अत्र अनुबन्धलोपानन्तरं धा प्लस य आतो युक् चिन्कृतोः इति आकारान्तस्य अङ्गस्य युगागमः निति प्रत्ययपरे धा प्लस युक् प्लस य आद्यन्तौ टकितौ इति अन्तावयः धा प्लस युक् प्लस य अनुबन्धलोपे धा प्लस य टाप् प्रत्यय यकार यकारोत्तरवर्ती अकारत्वात् टाप् प्रत्यये सु टाप् प्रत्ययस्य हल्ङ्यापि दीर्घ हल्ङ्यापि लोप सुलुक् कारणात् दाया धाया इति रूपम्। तदनन्तरं भोज्य। भोज्य इत्यत्र भुज पालनाभ्यवहारयोः इति रुधादिगणस्य उभयपदी धातु भुज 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 प्लस ण्यत् ऋहलोण्यत् इति हलन्तत्वात् ण्यत् प्रत्यये हलन्त्यं चुटु तस्य लोपः भुज प्लस य पुगन्तस्य लघुपदस्य च इति उपदा उकारस्य गुणादेशे ओकारे भोज प्लस य चुजोः कुघिन्यतोः इति कुत्वे प्राप्ते अत्र आवश्यके द्योते न्यावश्यके इति कुत्वनिषेधे भोज्य इति। अत्रापि आवश्यके द्योते नास्ति भोज्यं भक्ष्ये इति सूत्रं। See the next sutra on the same slide. Bhojyam bhakshe iti sutrena. All these words are ready-made given. You don't have to forcefully assume avashyake anywhere. कुत्रापि केवलं तत्र कुत्वस्य निषेधः करणीयः चेत् नि आवश्यके इति न वक्तव्यं। तत्र मूलरूपेण वृत्तौ आवश्यकम् अस्ति वा अवश्यं भोज्यम् इति न इति लिखितम् अस्ति वा तादृशं लिखितं नास्ति चेत् नित्यं नि आवश्यके इति कृत्वा कुत्वनिषेधः न करणीयः। अन्यानि तत्र सूत्राणि द्रष्टव्यानि। भोज्यं भक्ष्ये इति अत्र लेखिष्यामि। सत्यम् उभौ अपि लिखितं मया अत्र नोट्स् मध्ये। आदौ तु न्यावश्यके इति कुत्वनिषेधः एतत् सर्वं मया यदा लिखितं भवतां प्रक्रियादर्शिनी दृष्ट्वा न लिखितं महोदय। अधुना एव प्रेजेन्टेशन् कृते तत्र प्रक्रियादर्शिन्यां तत्र न्यावश्यके इति यत् लिखितं तत्र तदेव लिखितं। तदनन्तरं भोजन कक्षे तत्र प्रक्रियायाः तत्र वेब्सैट् मध्ये दर्शिकाया अस्ति तत्र निपातनानि न स्थापितानि। अतः भोज्यम् इति तत्र न्यावश्यक अवश्यं भवितुम् अर्हति परन्तु अत्र निपातनम् अस्माभिः अधीयते तस्य चिन्तनमध्ये क्रियमाणम् अस्ति। अतः तस्यां स्थितौ भोज्यं भक्ष्य इति वक्तव्यम्। अस्तु। It is right here the same next sutra here. अस्तु अग्रे गच्छामः। संचाय इति सम प्लस ची प्लस ञच्ची चायने इति धातोः अत्र क्रतौ कुण्डपाय संचायौ इति सूत्रेण सम्पूर्वकात् चिनोते धातोः न्य आयादेशौ निपात्यते।
साम प्लस ची प्लस ण्यत् संचीयते अस्मिन् सोमः इति संचायः क्रतु अत्र यतो नामः इति स्वरः साम प्लस चै प्लस य ची इत्यस्य अचोदिति इति वृद्धौ साम प्लस चै प्लस य आयादेशे संचाय पूर्ववत् मकारस्य मूनुस्वारः अनुस्वारस्य ई परसवर्णः संचाय इति रूपम् सप्तमं पाय इति धातु तु अस्त मांग माने इति पा प्लस ण्यत् पाय सानाय निकाय धाय मान हविर् निवास सामी धेनीषु इत्यनेन माङो ण्यत् प्रत्ययः आदेः पत्वं च निपात्यते तर्हि मकारस्य पकारे पा प्लस ण्यत् अत्रापि आतो युक् चिन् कृतोः इति आकारान्तस्य अङ्गस्य युगागमे निति प्रत्यये परे पा प्लस युक् प्लस य पाय इति रूपम् अष्टमम् उपचाय इति अत्रापि चीचायने इति धातु अग्नौ परिचायोपचाय समूह्याः इति उपपूर्वकात् चिनोतेर् ण्य आयादेशौ निपात्यते अत्र ची इत्यस्य अचोन्यति इति अजन्तस्य अङ्गस्य नित्ति प्रत्ययपरे वृद्धौ उप प्लस चै प्लस य आयादेशे उपचाय य उपचाय इति रूपम् अनन्तरं निकाय निचीयते अस्मिन् धान्यादिकम् इति निकाय नी प्लस चीचायने प्लस ण्यत् पाय सानाय निकाय धाय मान हविर् निवास सामी धेनीषु इति सूत्रेण नी पूर्वकात् चिनोतेः अधिकरणे ण्यत् प्रत्ययः निपात्यते तर्हि अस्य अर्थः भवति निवासः इति अत्र ची इति अजन्तस्य अङ्गस्य नित् प्रत्ययपरे वृद्धौ अचोनिति इति सूत्रेण नी प्लस चै प्लस य आयादेशः निपात्यते नी प्लस च प्लस आय निचाय आदिकुत्वम् अपि निपात्यते निकाय इति रूपं भवति निवासार्थे अन्तिमं चित्य इति अत्र ची चैने इत्यस्मात् धातोः चीयते असौ चित्योऽग्नि इत्यर्थे चित्याग्नि चित्ये च इति सूत्रेण भावे य प्रत्ययस्य निपातनम् अत्र तुग् अपि निपात्यते ची प्लस तुक् प्लस य चित्य इति रूपम् प्रश्नः महोदय अग्रे सरामः अत्र केवलं एकः विशेषः स्मर्तव्यः अत्र य इति निपातनमस्ति सम्यक् एव लिखितमस्ति परन्तु भिन्नमस्ति अतः पुनरेकवारं वदामि अस्माभिः इदानीं ण्यत् यत् क्यप इति त्रयः प्रत्ययाः पठ्यमानाः सन्ति परन्तु तत्र अस्य शब्दस्य विषये य इति प्रत्ययः निपात्यते किमर्थं तत्र स्वरभेदः आगच्छति यत् इति वदामश्चेत् तत्र स्वरितमिति भिन्नः स्वरः य इति वदामश्चेत् आद्युदात्तश्च इति तत्र भिन्नः स्वरः अतः केवलं स्वरनिर्धारणार्थम् अत्र नूतनः चतुर्थः प्रत्ययः निपातनरूपेण दत्तः अस्ति अग्रे सरामः एतद् द्वितीयप्रश्नमेव बहुकालं मया स्वीकृतम् अत्र के प्रकृत्य प्रत्ययान्तशब्दाः कर्तरि प्रयुज्यन्ते समग्रामावलीं ससूत्रं सवार्तिकं लिखत इति तत्र अस्य प्रश्नस्य किञ्चित् पीठिकां वदामि वस्तुतस्तु कृत्य प्रत्ययान्तशब्दाः नो चेत् कृत्य प्रत्ययाः प्रामुख्येन कर्मणि तथा भावे प्रयुज्यन्ते तयोरेव कृत्यर्थखलर्ताः इति परन्तु केषाञ्चन शब्दानां विषये कानिचन सूत्राणि तत्र सन्ति यत्र कर्मणि तथा भावे प्रत्ययविधानं न भवति अपितु कर्तर्थे प्रत्ययविधानं भवति तत्र एतेषां सर्वेषाम् आवली अत्र लेखनीया सम्यक् रूपेण उत्तरं लिखितमस्ति स्पष्टीकरोतु अस्तु आदौ षष्ठ एव प्रत्ययाः सन्ति तव्यत् प्रत्ययस्य तव्यत् तव्यानीरः इति सूत्रस्थ वार्तिकमस्ति
वसते वसे स्तव्यत् कर्तरि निच्च इति वार्तिकेन अत्र कर्तरि कर्तरि कृत्यप्रत्ययः तव्यत् प्रत्ययः प्रयुज्यते। वसति इति वास्तव्यः देवदत्तः इति, one who lives देवदत्ता इति। तदनन्तरम् अनीयर् प्रत्ययस्य उदाहरणं भव्यगेय प्रवचनीयोपस्थानीय जन्याप्लाव्या पात्या वा इति सूत्रेण अत्र उदाहरणं द्वयमस्ति। उपस्थानीयो अन्तेवासी गुरोः, अत्र कर्तरि अनीयर् प्रत्यय निपात्यते उपस्थानीय इति। तदनन्तरं प्रवचनीयो गुरु वेदस्य प्रवक्ता इत्यर्थे कर्तरि अनीयर् प्रत्ययः। तदनन्तरं ण्यत् प्रत्ययस्य एकमेव उदाहरणं पूर्वसूत्रेणैव भव्यगेय प्रवचनीयोपस्थानीय जन्याप्लाव्या पात्या वा इति सूत्रेण आपतति असौ आपात्यः इति, इत्युक्ते one who falls, आपात्य इति निपात्यते। तदनन्तरं यत् प्रत्ययस्य अजर्यं संगतं न जीर्यति इति अजर्यम्, अत्र अजर्यम् इति निपात्यते, संगतम् इति अर्थश्चेत् जीर्यते इति नैपूर्वक जृ वयोहानो इति धातोः यत् प्रत्यय निपात्यते, तेन अजर्य इति रूपम्। तदनन्तरं भव्यगेय प्रवचनीयोपस्थानीय जन्याप्लाव्या पात्या वा इति सूत्रेण भवति असौ इति भव्यः कर्तरि अचो यत् इति सूत्रः इति प्रत्ययः भव्यः इति। तदनन्तरं गेयो मानवकः साम्नां गा धातोः कर्तरि यत् निपात्यते। तृतीयं तु जायते असौ इति जन्यः, अत्रापि यत् आप्लवते असौ आप्लाव्यः, अत्रापि यत् प्रत्ययः कर्तरि अर्थे निपात्यते। तदनन्तरं क्यप् प्रत्ययस्य उदाहरणमस्ति। एतत् सर्वं गतगुरुवासरे भगिन्या उक्तमेव। राजसूर्य सूय मृषोद्य रुच्य कुप्य कृष्टपच्या व्यथ्याः इति सूत्रेण उदाहरणं त्रयं दत्तं। तत्र सरति इति सूर्यः कर्तरि क्यप् निपात्यते, रोचते असौ रुच्यः पुनः कर्तरि क्यप्, न व्यथ्यते इति अव्यथ्यः कर्तरि क्यप्, उदाहरणं त्रयम्। तदनन्तरं द्वितीयसूत्रम् अस्ति भिद्यौद्यौ नदे भिनति कूलम् इति भिद्य, एतदपि भगिन्या उक्तं कर्तरि क्यप् निपात्यते, भिदिर्विदारणे इति धातोः क्यप् प्रत्यय तेन गुणनिषेधः भेद्यः इति रूपम्। तदनन्तरम् उज्झति उदकम् इति उद्ध्यः, तत्र मूलधातु तु उज् उ ज झ, तत्र दकारः अपि निपात्यते। एकत्र तु उन्द् इति स्वीकृत्य उन्दी क्लेदने इत्यस्मात् क्यप् प्रत्यय स्वीकृत्य दकारम् अपि कृतम्, अनन्तरम् उज् इति अपि स्वीकृतम्। उज्झति उदकम् इति उद्यः कर्तरि क्यप्, एतदेव उद्यः इति रूपम्। उत्तमं, धन्यवादः। सम्यक् रूपेण सर्वेषाम् अपि अभ्यासानाम् उत्तराणि उक्तानि। अग्रे गच्छामः। धन्यवादः भगिनी। धन्यवादः। So thank you very much for volunteering. This is a big help. Agre gacchamaha, parantu tasmat purvam, just a reminder for a few instructions. It's very important to remember this. There are a few empty slots. Please add your names. I still have like 6 or 7 slots empty. I think exercise 68, 69, 70, 71. So all these 4 exercises, you can add your name to one slot. You don't have to volunteer for 2 questions. You can just volunteer for 1 question. Please add your name to the empty slot and send me the homework answer sheets as soon as possible, because I have to also
rewrite them for some answers, for reformat them, send back to you, discuss some instructions with you, and so on. Another reminder is about the midterm examination. We will have the midterm examination in the first week of October, 1st to 6th October. Pariksha will contain 100 marks, all objective type questions. The most important thing is that the 50% of the exam paper will be set from you all. The deadline for sending the answers to the homework, the questions and the answers is 31st August, the end of this month, because I will need the month of September to scan all the answer sheets, remove duplicates, make sure that the questions format is correct, adheres to proper structure, and so on. So before 31st October, please send 31st August. Before 31st August, please send 10 questions along with the answers. Any style objective type questions are within the syllabus, nothing outside the syllabus. Within the syllabus, it should be related to one of the PPTs from 1 to 72. And that this will also help you all in revising the material, coming up with or understanding the concepts that you have not understood earlier, and so on. So I have not received a single submission till now. If I don't get anything by end of 31st August, then obviously the entire 100 marks of question paper I will be setting. But I would like to give you an opportunity to set the at least the 50% of the exam paper. So I wanted you to participate in this. So that's it about the instructions. Agachamaha. We will take one more exercise and then stop. यदि अस्य अभ्यासस्य सर्वाणि अपि उत्तराणि अद्यतनवर्गे न उच्यन्ते तदा तर्हि श्वस्तनवर्गे अपि अनेनैव अभ्यासेन प्रारम्भं करिष्यामः. So I am going to invite Swaminatha again. He had volunteered for the 41st exercise, and again now he is volunteering for the 47th exercise. So namaste, Mahoday. Can you hear me? Yes, I can hear. Is there a noise or background noise? A little earlier it was there. Idanim tu samyak asti. Is it better now or not? Now it's better now. Yes. Namaskar. I don't have to introduce myself again, right? I can tell. No, you don't have to introduce yourself again. You can directly start with the answers. Okay. So, 47th exercise. Prashnaha, ekam prashnaha. Sutrani svabhashaya spashtīkrita. Drashcho vopadayoho lamanyatarasya. 6.4.47. अत्र अनेन सूत्रेण सम्पूर्णसूत्रं रश्चः र उपदयोः अन्यतरस्यां रम् आर्धधातुके आर्धधातुके प्रत्यये परे रश् धातोः रेफस्य तथा उपधावर्णस्य विकल्पेन रम् इति आगमः भवति. रम् अयम् इति निप् आगमः अस्ति. अतः घटचोन्त्यात्तरः इत्यनेन सूत्रेण अयम् अन्तिमस्वरात् अनन्तरम् आगच्छति. अत्र बकारः इत्संज्ञकः अकारश्च उच्चारणार्थः अस्ति. अतः प्रयोगे केवलं ऋ इत्येव दृश्यते. तथा च अस्मिन् आगमे कृते रेपस्य तथा उपधावर्णस्य लोपः भवति. तेषां स्थाने ऋ विधीयते आगच्छति इति आशयः. इत्युक्ते वर्तमानसूत्रेण द्रश्च इत्यस्य रेपसकारयोः लोपं कृत्वा ऋ इत्यस्य आगमः विधीयते. The prakriya is given below. Brush is A G. Repasya sakarasya cha lope krute bhu A Sh. Antyate achaha paraha ir agamaha bhavati. Bhu A R J braj bhaj. Tata nyat pratyaya pare. Brashcha plus nyat bhaj plus ya. Bhajya iti rupam siddhyate. अयम् आगमः विकल्पेन भवति. अतः आगमं विना ब्रज्य, right? Is it right? ब्रज or should be ब्रज्य इति रूपं सिद्ध्यति. महोदय. वदतु. Yeah, that ब्रज, see, अयम् आगमः विकल्पेन भवति. अतः आगमं विना should be ब्रज्य इत्यपि रूपं सिद्ध्यति, right? Not ब्रज. सम्यक्. So, second question. Dhatoho tan nimittasya. Any questions on this one? Mahodaya? No. If there are questions, I'll mention.
If I don't mention, then there are no questions over here. धातोः तन्निमित्तस्यैव 6.1.8 सम्पूर्णसूत्रं धातोः ई प्रत्यये तन्निमित्तस्यैव यचः वान्तः संहितायां यकारादौ प्रत्यये परे धातोः ओकार अवकारयोः वान्तादेशः तदा एव भवति यदा सः ओकारः अवकारः तेन यकारादिप्रत्ययेन निर्मितः अस्ति। यदि कश्चन यकारादिप्रत्ययः धातोः परः आगच्छति तर्हि वान्तो इ प्रत्यये इत्यनेन सूत्रेण ओकार अवकारयोः यकारादि प्रत्यये परे क्रमेण अव आव् आदेशः भवन्ति। अस्मिन् सूत्रे यद्यपि एच् इत्यस्य अनुवृत्तिः क्रियते तथापि आदेशः वान्तः पकारान्तः अस्ति। अतः केवलम् ओकार अवकारयोः विषये एव अस्य सूत्रस्य प्रयोगः भवति। यदि ओकारात् अवकारात् परः यकारादि प्रत्ययः आगच्छति तर्हि ओकारस्य स्थाने अव आदेशः तथा औकारस्य स्थाने आव् आदेशः विधीयते। यथा फर्स्ट एग्जाम्पल द्वि छेदने धातोः अचो यते सूत्रेण यते प्रत्यये कृते सार्वधातुक आर्धधातुकयोः इत्यनेन उकारस्य गुणादेशः ओकारः विधीयते। तदा लो प्लस् य अस्याम् अवस्थायां धातोः तन्निमित्तस्यैव सूत्रेण ओकारस्य अव आदेशः भवति। यतः अत्र निर्मितः ओकारः यत् प्रत्ययेनैव निर्मितः अस्ति अतः अग्रे लव्य इति उक्तिः सिद्ध्यति। लो becomes इल् प्लस् औ प्लस् य लव्य लव्य। तथैव द्वितीय धातोः यत् प्रत्यये परे अचो इति इत्यनेन उकारस्य वृद्धिः औकारः भवति। तदा लौ प्लस् य अस्याम् अवस्थायां धातोः तन्निमित्तस्यैव अनेन सूत्रेण औकारस्य आव् आदेशः भवति। यतः अत्र निर्मितः औकारः यत् प्रत्ययेनैव निर्मितः अस्ति अतः अग्रे लाव्य इति रूपं सिद्ध्यति। इल् प्लस् आव् प्लस् य लाव्य लाव्य इति। त्रयः प्रश्नः को हन्तेर्निन्येषु 7.3.54 सम्पूर्णसूत्रं हन्तेः अङ्गस्य ह कुः नितोः ह कुः नित् नेषु सूत्रार्थः हन् धातोः अङ्गस्य हकारस्य कृत्वं भवति यत् प्रत्यये परे नित् प्रत्यये परे नकारे प्रत्यये परे। हन् धातोः यः हकारः तस्य नित् प्रत्यये परे नित् प्रत्यये परे नकारे परे कुत्वं भवति। हकारस्य वाक्यप्रयत्नः संवारः नादघोषमहात्प्राणः अतः तादृश कवर्गीयः गकारः हकारस्य स्थाने आगच्छति। यथा अनुधातोः ऋलोर्ण्यत् इति ण्यत् प्रत्यये परे नत् प्रत्यये कृते अनु प्लस् ण्यत् इत्यत्र हकारस्य गकारादेशं कृत्वा घात्य इति रूपं भवति। प्रक्रिया अयम्। हनः हिंसगत्योः हिंसागत्योः अदादिः तस्मैपदी अनिर्भाति। हन् उपदेशे च अनुनासिक इति तस्य लोपः हन् प्लस् ण्यत् ऋलोर्ण्यत् इति सूत्रेण हन् प्लस् य हलन्त्यम् इति अन्तिमव्यञ्जनस्य इत्संज्ञा चुटु इति आदिवर्णस्य इत्संज्ञा तस्य लोपः इति लोपः। घन् प्लस् य को हन्तेर्निन्येषु इति हकारस्य कृत्वे गकारः गत् प्लस् य हनस्थोच्छिन्नलोः इति नकारस्य तकारादेशः गात् प्लस् य अतः उपदायाः इति उपदा अकारस्य वृद्धिः आकारः घात्य। प्रश्नः चतुर्थः प्रश्नः उपदायाश्च सम्पूर्णसूत्रं धातोः उपदायाः ऋतः इति सूत्रार्थः धातौ विद्यमानस्य उपदा ऋकारस्य ऋकारादेशः भवति। येषां धातूनाम् उपदावर्णः दीर्घऋकारः अस्ति तस्य अनेन सूत्रेण इ आदेशः भवति इति अर्थः। अत्र किमपि निमित्तं नोपेक्षते। अनेन सूत्रेण निर्दिष्टः इ आदेशः उरन् रपरः इत्यनेन रपरः वर्तते। इत्युक्ते अस्माभिः विकारात् परः रेपः आगच्छति। यथा कृतकं संशब्देन चुरादि उभयपदी सेट् कृत्
उपदेशे अनुनासिके इति तस्य लोपः कृ सत्यापापाशरूपः वीणाथूलश्लोकसेन लोम वचवत् pardon me, it's too long, I haven't practiced. निच इति स्वार्थे नित्यं निच प्रत्यये प्राप्ते वा निजन्ताश्चरादयः इति घनसूत्रेण निच प्रत्ययस्य विकल्पेन अप्राप्ते कृत् प्लस नित् विहलोर्ण्यत् इत्यनेन सूत्रेण कृत् प्लस य हलन्त्यम् इति अन्तिमव्यञ्जनस्य संज्ञा चुटु इति आदिवर्णस्य संज्ञा तस्य लोपः कित् प्लस य उपदायाश्च वरण्रपरः कीर्त प्लस य उपदायांच इति तक् यक् वर्णस्य दीर्घादेशः कीर्त्य इति रूपं सिद्ध्यते. Next one. उपदायांच 7.2.78 सम्पूर्णसूत्रं धातोः उपदायोः हल्परयोः ओः उपदायाः इति दीर्घः सूत्रार्थः धातोः उपदाभूतौ हल्पनौ द्वौ रेपवकारौ भाभ्यां पूर्वस्य इक् वर्णस्य दीर्घादेशः भवति. यदि धातौ अन्तिमवर्णः हल् वर्णः अस्ति उपदावर्णः रेपः वकारः वा अस्ति तस्मात् रेपवकारात् पूर्वम् इक् वर्णः अस्ति तर्हि तस्य इक् वर्णस्य दीर्घादेशः भवति. अत्र किमपि अन्यत् निमित्तं नोपेक्षते यथा कुर्त् क्रीडायां वादिगणम् आत्मनेपदी सेट् कुर्त् उपदेशे च अनुनासिके इति तस्य लोपः कुर्द् प्लस ण्यत् ऋहलोर्ण्यत् कुर्द् प्लस य हलन्त्यम् इति अन्तिमव्यञ्जनस्य इत्संज्ञा चुटु इति आदिवर्णस्य इत्संज्ञा तस्य लोपः कूर्द् प्लस य उपदायांच इति इक् वर्णस्य दीर्घादेशः कूर्द्य इति रूपं सिद्ध्यते. प्रश्नः द्वितीयः यत् प्रत्यये परे जायमानं कुत्वं सोदाहरणं विवृणुत. यत् प्रत्यये परे कुत्वस्य विधानं चजोः को गिन्यतोः वार्तिकं निष्ठायाम् अनिट् इदः इति वाक्यम्. अतः यस्मात् विहितस्य निष्ठाप्रत्ययस्य इडागमः न भवति तदन्तस्य चकारान्तस्य चकारान्तस्य च धातोः यत् प्रत्यये परे कुत्वम् उच्यते. यथा दुपजश् वाक्ये इति चकारान्तः धातुः अनिट् अस्ति अतः अस्मात् परस्य निष्ठाप्रत्ययस्य इडागमः न भवति. अतः यत् प्रत्यये परे अस्य चकारस्य कृत्वे ककारः भवति. दुपजेश् प्लस यत् वाक्य विशेषः यदि निष्ठाप्रत्ययस्य इडागमः भवति तर्हि अत्र कुत्वं न विधीयते. यदा शुच् धातोः त प्रत्ययान्तं रूपं शुचित इत्यत्र इडागमः भवति अतः यत् प्रत्यये परे कुत्वं न जायते. यथा शुच् प्लस यत् शोच्य. अस्य अपवादाः 7.3.59 न पादेः खवर्गस्य वर्णः यस्य आदौ विद्यते तस्य यत् प्रत्यये परे कुत्वं न भवति. पूज् प्लस यत् पूज्य परन्तु निष्ठाया वनितः इति वक्तव्यम् इति वार्तिकेन सिद्धेति इदं अनावश्यकम्. 7.3.60 आदिभ्रज्योश्च अज धातोः व्रज धातोः च यत् प्रत्यये परे कुत्वं न भवति. एतत् सूत्रम् अपि निष्ठायाम् अनिटः इति वक्तव्यस्य उपस्थितौ अनावश्यकं यतः एतयोः भिन्नः निष्ठाप्रत्ययः सेट् अस्ति. अज धातोः तु अजेर् यगम्यपोः इति बि आदेशे प्रत्ययः नैव भवति. 7.3.63 वञ्जेर्गतौ वंशेर्गतौ वंशुं गतौ इत्यस्मात् नत्य प्रत्यये परे कुत्वं न भवति. वंश प्लस वंश्य. 7.3.65 ज्ञ आवश्यके ज्ञे परतः आवश्यकेऽर्थे खवर्गः न भवति. यथा अवश्यं पच्यते इति अवश्यपाच्य. 7.3.66 यजयारुच यजया चरुच प्रवचच्च वार्तिकम्. त्यजेस् यज याच रुच प्रवच अर्च त्यज एतेषां
ण्यति प्रत्यये परे उत्पन्न भवति यतः अज प्लस ण्यति याच्य ऋच प्लस ण्यति रोच्य वचो शब्दसंज्ञायां सप्तसंज्ञा भिन्ने अर्थे वचो ण्यति इत्यत्र उत्पन्न भवति वचो प्लस ण्यति वाच्य सप्तसंज्ञायां तु भवत्येव वाक्यं which we saw in the previous exercise she explained प्रयोज्य नियोज्यौ शक्यार्थे प्र प्लस युज प्लस ण्यत प्रयोज्य नि प्लस युज प्लस ण्यत नियोज्य एतौ शब्दौ शक्यार्थे निपात्य अत्र कुत्वं न भवति भोज्यं भक्षे भुज प्लस ण्यत भोज्य अयं शब्दः पक्ष्यम् अस्मिन् अर्थे निपात्यते अत्र कुत्वं न भवति धन्यवादः. Thank you very much. I can mute you. सम्यक् रूपेण पाठितम्. इदानीम् अत्र प्रश्नाः सन्ति चेत् वदन्तु, नो चेत् अत्रैव समापयामः. We covered with a pretty good speed today. We covered 3 exercises. That's the speed that I have in mind. So I don't want to go more than 3 exercises per class. It also becomes overload for me to correct and create the answer sheets every week. So श्वस्तनवर्गे शक्यं चेत् 3, नो चेत् 2 अभ्यासयोः उत्तराणि पठामः. सो अद्य अत्रैव समापयामः. श्वः पुनरेकवारम् अस्मिन्नेव समये वर्गः भविष्यति. अष्टाध्ये जगन्माता यस्य चित्तात् समुत्थिता वेदानाम् उपकाराय तस्मै पाणिनये नमः. शब्द ब्रह्म समाराध्य कृतवान्यो विलक्षणं सर्वाश्चर्यमिदं शास्त्रं तस्मै पाणिनये नमः. येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः. धन्यवादः.